श्री विष्णु कवच स्तोत्रम। ब्रह्मन् श्री विष्णु कवचम कीदृश्यं किं प्रपालकम केनोक्तं क ऋषिश्छन्दः दैवतं कीदृशं मुने हरिश्चंद्र प्रवक्ष्यामि शृणु वा वहितोऽधुना। श्री विष्णु कवचम दिव्यम रहस्यं सर्वगोपितं सृष्टियादो कमलस्थाय ब्रह्मणे हरिणोदितं कारुण्येन मम प्रोक्तं ब्रह्मणो क्षीरसागरे गोपनीयं प्रयत्नेन भवता च जयप्रदम्। ओम अस्य श्री विष्णु कवच स्तोत्र महामंत्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ओम केशवाय अंगुष्ठाभ्यां नमः। ओम नारायणाय तर्जनाभ्यां नमः। ओम माधवाय मध्यमाभ्यां नमः। ओम गोविंदाय अनामिकाभ्यां नमः। ओम विष्णवे कनिष्ठिकाभ्यां नमः। ओम मधुसूदनाय करतलकय पृष्ठाभ्यां नमः। ओम त्रिविक्रमाय हृदयाय नमः। ओम वामनाय शिरसे स्वाहा। ओम श्रीधराय शिखाय वषट्। ओम ऋषिकेशाय कवचाय हुं। ओम पद्मनाभाय नेत्राभ्यां वषट्। ओम दामोदराय अस्त्राय फट्। भूर्भुवः स्वरोमीति दिग्बन्धः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोभासितांगं पुण्योपेतं पुण्डरीकायताक्ष्यं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ओम पूर्वतो मां हरिः पातु पश्चात् श्रीसदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्ता सारंगभ्रसदा पादो पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममावयै पातुं नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यासानां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवो मे पातु भूमा च ललाटे मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपभयोऽवतु माधवः सर्वेभ्यो दुरिते भयस्य पातु मां पुरुषोत्तमः। इदं श्री विष्णु कवचम् सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाशरं परं त्रिसन्ध्यं यः पठेत् शूद्रः सर्वत्र विजयी भवेत्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोभासितांगं पुण्योपेतं पुण्डरीकायताक्ष्यं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ओम पूर्वतो मां हरिः पातु
पश्चात् श्रीसदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्ता सारंगभ्रसदा पादो पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममावयै पातुं नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यासानां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवो मे पातु भूमा च ललाटे मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपभयोऽवतु माधवः सर्वेभ्यो दुरिते भयस्य पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाशरं परं त्रिसन्ध्यं यः पठेत् शुद्रः सर्वत्र विजयी भवेत् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोभासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीसदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्ता सारंगभ्रसदा पादो पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममावयै पातुं नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यासानां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवो मे पातु भूमा च ललाटे मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपभयोऽवतु माधवः सर्वेभ्यो दुरिते भयस्य पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाशरं परं त्रिसन्ध्यं यः पठेत् शुद्रः सर्वत्र विजयी भवेत् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोभासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं
सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीसदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्ता सारङ्गभ्रः पादो पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममावयै पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यासानां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवो मे पातु भूमा च ललाटे मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपभयोऽवतु माधवः सर्वेभ्यो दुरिते भयस्य पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाशरं परं त्रिसन्ध्यं यः पठेत् शूद्रः सर्वत्र विजयी भवेत् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्गं कौस्तुभोभासिताङ्गं पुण्योपेतं पुण्डरीकायताक्ष्यं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीसदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्ता सारङ्गभ्रः पादो पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममावयै पातुं नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यासानां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवो मे पातु भूमा च ललाटे मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपभयोऽवतु माधवः सर्वेभ्यो दुरिते भयस्य पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाशरं परं त्रिसन्ध्यं यः पठेत् शूद्रः सर्वत्र विजयी भवेत् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं
सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोभासितांगं पुण्योपेतं पुण्डरीकायताक्ष्यं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीसदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्ता सारङ्गभ्रः पादो पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममावयै पातुं नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यासानां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवो मे पातु भूमा च ललाटे मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपभयोऽवतु माधवः सर्वेभ्यो दुरिते भयस्य पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जचाप तत्काले स्यात् परश्चाशरं परं त्रिसन्ध्यं यः पठेत् शुद्रः सर्वत्र विजयी भवेत्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोभासितांगं पुण्योपेतं पुण्डरीकायताक्ष्यं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीसदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्ता सारङ्गभ्रः पादो पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममावयै पातुं नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यासानां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवो मे पातु भूमा च ललाटे मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपभयोऽवतु माधवः सर्वेभ्यो दुरिते भयस्य पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जचाप तत्काले स्यात् परश्चाशरं परं त्रिसन्ध्यं यः पठेत् शुद्रः सर्वत्र विजयी भवेत्। शान्ताकारं भुजगशयनं
पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोभासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीसदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्ता सारङ्गभ्रः पादो पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममावयै पातुं नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यासानां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवो मे पातु भूमा च ललाटे मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपभयोऽवतु माधवः सर्वेभ्यो दुरितेभयस्य पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाशरं परं त्रिसन्ध्यं यः पठेत् शूद्रः सर्वत्र विजयी भवेत् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोभासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीसदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्ता सारङ्गभ्रः पादो पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममावयै पातुं नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यासानां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवो मे पातु भूमा च ललाटे मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपभयोऽवतु माधवः सर्वेभ्यो दुरितेभयस्य पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं
सर्वशत्रुविनाशनम् एवं जचाप तत्काले स्यात् परश्चाशरं परम् त्रिसन्ध्यं यः पठे शूद्रः सर्वत्र विजयी भवेत्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोभासितांगं पुण्योपेतं पुण्डरीकायताक्ष्यं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीसदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्ता सारंगभ्रसदा पादो पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममावयै पातुं नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यासानां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवो मे पातु भूमा च ललाटे मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपभयोऽवतु माधवः सर्वेभ्यो दुरिते भयस्य पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जचाप तत्काले स्यात् परश्चाशरं परम् त्रिसन्ध्यं यः पठे शूद्रः सर्वत्र विजयी भवेत्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोभासितांगं पुण्योपेतं पुण्डरीकायताक्ष्यं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पश्चात् श्रीसदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दनी पातु अधस्ता सारंगभ्रसदा पादो पातु सरोजांगी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः उरु पातु त्रिविक्रमः गुह्यं पातु ऋषिकेशः पृष्ठं पातु ममावयै पातुं नाभिं ममानन्तः कोक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नरकेशरी करो मे कालियारातिः भुजो भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यासानां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आश्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवो मे पातु भूमा च ललाटे मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम्
आपभयोऽवतु माधवः सर्वेभ्यो दुरिते भयस्य पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम्। एवं जजाप तत्काले स्यात् परश्चाशरं परम्। त्रिसन्ध्यं यः पठेत् शूद्रः सर्वत्र विजयी भवेत्। इति श्री विष्णुकवचस्तोत्रम् श्रीनारायणार्पणमस्तु। ओम श्री नारायणाय नमः।